श्रीकृष्णकृत श्रीशिवपञ्चरत्नस्तुति श्रीकृष्ण उवाच मत्तसिन्धुरमस्तकोपरि नृत्यमानपदाम्बुजं भक्तचिन्तितसिद्धिदानविचक्षणं कवलेक्षणं भुक्तिमुक्तिफलप्रदं भवपद्मजाक्षुतपूजितं कृत्तिवाससमाश्रये मम सर्वसिद्धिदमीश्वरम् वित्तदप्रियमर्चितं कृतकृच्छतीव्रतपश्चरै मुक्तिकामिभिराश्रितैर्मुनिभिदृढामलभक्तिभिः मुक्तिदम् निजपादपम् कजसक्तमानस योगिनाम् कृत्तिवासमाश्रये मम सर्वसिद्धिदमेश्वरम् कृत्तदक्षमखादिपम् वरवीरभद्रगणेन वै यक्षराक्षसमर्त्य किन्नरदेवपन्नगवन्दितं सरोरुहम् कृत्तिवाससमाश्रये मम नगजापयोधर नक्थनाथकलाधरं नगजापयोधरनीरजालिप्तचन्दनपङ्ककुङ्कुमपङ्किलामलविग्रहं विधायकं सकलप्रभुम् कृत्तिवाससमाश्रये मम सर्वसिद्धिदमीश्वरम् रक्तनीरजतुल्यपादपयोज सण्मणिनूपुरं पत्तनत्रय देहपाटणपङ्कजाक्षशिलीमुखम् वित्तशैलशरासनम् पृथुषिञ्जिनीकृत कृत्तिवाससमाश्रये मम सर्वसिद्धिदमीश्वरम् यः पटेच्छ दिने, दिने स्तव पञ्चरत्नमुमापते प्रातरेव मया कृतम् निखिलाघतूलमहानलम् तस्य पुत्रकळत्रमित्रधनानि सन्तु कृपाबलात् ते महेश्वरशङ्कराखिल विश्वनायकशाश्वत इति शिवमहापुराणे श्री कृष्ण कृता श्री शिव पंचरत्न स्तुतिहि